सिद्धेभ्यः ॐ नमः सिद्धेभ्यः, ॐ नमः सिद्धेभ्यः। श्री वीतरागाय नमः। ॐ नमो अरहते भगवते श्रीमते श्रीमत्पार्श्वतीर्थङ्कराय द्वादशगणप्रवेष्टिताय शुक्लध्यान पवित्राय सर्वज्ञाय स्वयंभुवे सिद्धाय बुद्धाय त्रिलोकशङ्कराय सत्यजानाय सत्यब्रह्मणे धरणिनिर्गुणामुडिनमुडिताय ऋषियारेका श्रावश्राविका प्रमुक्ततो संगो सर्गविनाशनाय घातीकरं क्षयङ्कराय, घातीकरं क्षयङ्कराय अपवयम् अस्माकं मृत्युं अतिकामं रतिकामं क्रोधम् अग्निं सर्वशत्रुं सर्वोपसर्गं सर्वविघ्नं सर्वभयं सर्वराजभयं सर्वचोरभयं सर्वदुष्टभयं सर्वमृगभयं सर्वात्मभयं सर्वपरिमन्त्रं सर्वशूलरोगं सर्वक्षयरोगं सर्वकुष्ठरोगं सर्वक्रूररोगं सर्वनरमारिं सर्वगजमारिं सर्वाश्वमारिं सर्वगोमारिं सर्वमहिषमारिं सर्वधान्यमारिं सर्ववृक्षमारिं सर्वगुल्मारिं सर्वपत्रमारिं सर्वपुष्पमारिं सर्वफलमारिं सर्वराष्ट्रमारिं सर्वदेशमारिं सर्वविश्वमारिं सर्ववेतालशाकिनीभयानिं सर्ववेदनीयं सर्वमोहनीयं सर्वकर्माष्टकम्। ॐ सुदर्शन महाराज चक्रविक्रम शततेजोबल शौर्यवीर शान्तिं सर्वजनानन्दिनं सर्वभव्यानन्दिनं सर्वगोकुलानन्दिनं सर्वग्राम नगर खेत कर बटमंडो तन्द्रोणमुख संवाहनानन्दिनं सर्वलोकानन्दिनं सर्वदेशानन्दिनं सर्वयजमानानन्दिनं सर्वं दुःखं हनहन दे दे पच पच कुट कुट शीघ्रं शीघ्रं यत्सुखं त्रिषु लोकेषु व्याधि वृष्णम् आभ्यं क्षेममारोग्यं स्वस्तिरस्तो धीयते शिवमस्तो। कुलगोत्रधन्नान्यं सदास्तो श्रीचन्द्रप्रोवास पूज्यमल्ली वर्धमान प्रसिद्ध शीतलनाथ मुनीशुव्रतनाथ नेमिनाथ पार्श्वनाथ तेभ्यो नमः। यत्नेन मन्त्रेण उग्रार्थं गन्धोदकधारावृष्णां करोमि। श्री शान्तिरस्तु, शिवमस्तु, जयोस्तु, नित्यमारोग्यमस्तु। शांतिधारा करता रहा पुण्यार्जक स्वर्गीय श्रीमती विदोलता की पुण्यतिथि पर श्री अमर कुमार जी, मनोज, ममता, दीपक, नीता, सन्नी, दिव्या, पायल, ईशान, तनीषा, ज्योति, अभय गोधा एवं समस्त बोहरा परिवार, अमर कुमार, मनोज कुमार बोहरा परिवार, योगेश हार्डवेयर इम्फाल निवासिनः सर्व उपस्थित गणानां सर्व जैन समाज इम्फाल, सर्व जैन समाज भारतवर्षे, सर्व ऋषि मुनि आर्का श्रावश्रावकाणां च सर्वश्रीवाणां सर्वेषां तुष्टिरस्तु, पुष्टिरस्तु, कल्याणमस्तु, सुखमस्तु, अभिवृद्धिरस्तु, दीर्घायुरस्तु, कुलगोत्रधन्यानि सदास्तु। ॐ ह्रीं अरं नमो संपूर्ण कल्याण मंगल लोक मोक्ष प्रदाशिष्य भवतो। ॐ नमो अर्हते भगवते श्रीमते प्रक्षुणाशेष दोष कल्विषय दिव्य तेजो मूर्ते नमः। श्री शांतिनाथाय शांतिकराय सर्वविघ्न प्रणाशनाय सर्वरोगाप मृत्यु विनाशनाय सर्वपरग्रह छिद्रोपद्रोह विनाशनाय सर्वछाम नामरकृत विघ्न विनाशनाय ॐ ह्रां ह्रीं ह्रूं ह्रौरः नमः। शांति धारा करता रहा स्वर्गीय श्रीमती विदुलता की पुण्यतिथि पर स्वर्गीय श्री अमर कुमार जी, मनोज, ममता, दीपक, नीता, सन्नी, दिव्या, पायल, ईशा, तनीषा, ज्योति, अभय गोधा एवं समस्त बोहरा परिवार, अमर कुमार, मनोज कुमार बोहरा परिवार एवं योगेश हार्डवेयर इम्फाल निवासिनः सर्व उपस्थित गणानां सर्व जैन समाज इम्फाल, सर्व जैन समाज भारतवर्षे, सर्व ऋषि मुनियार्का श्रावश्रावकाणां च सर्वश्रीवानां सर्वेषां सर्वशान्तिं कुरु कुरु, तुष्टिं कुरु कुरु, पुष्टिं कुरु कुरु। वषट् स्वाहा। शान्ति शिरोधृत जिनेश्वर शासनानां शान्ति निरन्तर तपो भावितानां शान्ति कषाय जयजृम्भित वैभवानां शान्ति स्वभाव महिमानमुपागतानाम् उद्भूत भीषण जलोदर वारि भोगिना स्वच्छं दशामुपगता श्रुतजीविताशा त्वत्पाद पङ्कज रजोमृत दिग्ध देह मर्त्या भवन्ति मकरध्वज तुल्य। प्रतिपालकानां यतेन सामान तपोधनानां देशस्य राष्ट्रस्य कुलस्य राज्ञ करोतु शान्ति भगवान् जिनेन्द्र, करोतु शान्ति भगवान् जिनेन्द्र, करोतु शान्ति।